शान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य दस्युमद्यागतोरणम् उपगम्याम् प्रतिग्रामम् अगस्त्यो भगवांस्तदम् राम राम महाबाहो येन सर्वान् नरीन् वत्स समरे विजयिष्यसे आदित्य हृदयम् पुण्यम् सर्वशत्रु विनाशनम् जयावहम् जपम् नित्यम् अक्षयम् परमम् शिवम् सर्वमङ्गल माङ्गल्यम् सर्व पाप प्रणाशनम् चिन्ता शोक प्रशमन आयुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुर नमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मि भावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदा कालो यमः सोपो पितरो वसव साध्या वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्षिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनसम्भुस्मान् हिरण्यगर्भा शिशिरः तपनो हस्करो रविः व्योमनाथस्तमो भेदि ऋग्यजुसाम पारगः व्योमनाथ विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गलः सर्वतापनः ताराणाम् अदीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः ब्रह्मप्रबोधाय व्यासाय नमो नमः ब्राह्मणाय सूर्याय चंद्रमस्यसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने देवाय ज्योतिषाम् पतये नमः एतत् श्रुत्वा
अपेक्षा निष्ठा